नमो नमः। सप्तमी कक्ष्यायाः रुचिरा इति पाठ्यपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। चतुर्थपाठः। पाठस्य नाम अस्ति हास्य बालकविसम्मेलनम् इति। अधुना चतुर्थपाठस्य अभ्यासभागं परिशीलयामः। प्रथमः अभ्यासः। उच्चारणं कुरुत। अहं वदामि, भवन्तः अनुवदन्तु। उपरि, नीचैः, कदापि, कुत्र, अधः, बहिः, अन्तः, कदा, उच्चैः, अलम्, पुनः, एकदा। एतानि पदानि अव्ययपदानि सन्ति। द्वितीयः अभ्यासः। मञ्जूषातः अव्ययपदानि चित्वा वाक्यानि पूरयत। प्रियछात्राः, मञ्जूषायाम् अलम्, अन्तः, बहिः, अधः, उपरि इति अव्ययपदानि सन्ति। एतानि पदानि वाक्ये योजनीयानि। क भागं पश्यामः। वृक्षस्य खगाः वसन्ति। खगाः कुत्र वसन्ति? खगाः वृक्षस्य उपरि वसन्ति। तर्हि उत्तरम् अस्ति वृक्षस्य उपरि खगाः वसन्ति। उपरि इति पदेन सह षष्ठी विभक्तिपदं भवति। अत्र पश्यन्तु, वृक्षस्य इति षष्ठी विभक्तिरूपम् अस्ति। ख भागं पश्यामः। विवादेन। अत्र अलम् इति पदं योजयामः। अलम् विवादेन इत्युक्ते विवादः मास्तु इत्यर्थः। अलम् इति पदं यत्र भवति तत्र तृतीया विभक्तिपदं भवति। अत्र विवादेन इति तृतीया विभक्तिपदम् अस्ति किल। ग भागं पश्यामः। वर्षाकाले गृहात् मा गच्छ। वर्षाकालः अस्ति। वर्षाकाले गृहात् कुत्र मा गच्छ? उत्तरम् अस्ति वर्षाकाले गृहात् बहिः मा गच्छ। बहिः इति पदस्य योगे पञ्चमी विभक्तिः भवति। अतः अत्र गृहात् इति पञ्चमी विभक्तिरूपं खलु। घ भागं पश्यामः। मञ्चस्य श्रोतारः उपविष्टाः सन्ति। चित्रं पश्यन्तु। मञ्चस्य कुत्र श्रोतारः उपविष्टाः सन्ति? उत्तरम् अस्ति मञ्चस्य अधः श्रोतारः उपविष्टाः सन्ति। अधः इति पदेन सह षष्ठी विभक्तिपदं भवति। अत्र पश्यन्तु, मञ्चस्य इति षष्ठी विभक्तिरूपम् अस्ति। ङ भागं पश्यामः। छात्राः विद्यालयस्य प्रविशन्ति। चित्रं पश्यन्तु। छात्राः विद्यालयस्य कुत्र प्रविशन्ति? उत्तरम् अस्ति छात्राः विद्यालयस्य अन्तः प्रविशन्ति। अन्तः इति पदेन सह षष्ठी विभक्तिपदं भवति। अत्र पश्यन्तु, विद्यालयस्य इति षष्ठी विभक्तिरूपम् अस्ति। तृतीयः अभ्यासः। अशुद्धं पदं चिनुत। क भागे कानिचन क्रियापदानि दत्तानि सन्ति। तेषु अशुद्धं क्रियापदं किम् इति पश्यामः। गमन्ति, यच्छन्ति, पृच्छन्ति, धावन्ति इति। गमन्ति इति पदं शुद्धं वा? न, गमन्ति इति पदं शुद्धं न अस्ति। तर्हि गमन्ति इत्यस्य शुद्धरूपं किम्? गच्छन्ति इति शुद्धरूपम् अस्ति। यच्छन्ति इति पदम् अस्ति, शुद्धम् अस्ति। पृच्छन्ति इति पदम् अस्ति, शुद्धम् अस्ति। धावन्ति इति पदम् अस्ति, शुद्धम् अस्ति।
अतः अत्र गमन्ति इति पदम् अशुद्धम् अस्ति। ख भागे कानिचन पदानि दत्तानि सन्ति। एतानि तृतीया विभक्ति रूपाणि सन्ति। तेषु किम् अशुद्धम् इति पश्यामः। रामेण, गृहेण, सर्पेण, गजेण इति। रामेण इति रामशब्दस्य तृतीया विभक्तेः एकवचनम् अस्ति, शुद्धम् अस्ति। गृहेण इति गृहशब्दस्य तृतीया विभक्तेः एकवचनम् अस्ति, शुद्धम् अस्ति। सर्पेण इति सर्पशब्दस्य तृतीया विभक्तेः एकवचनम् अस्ति, शुद्धम् अस्ति। गजेण इति शुद्धं किम्? न, गजेण इति शुद्धं न अस्ति। तर्हि शुद्धं किम्? गजशब्दस्य तृतीया विभक्तेः एकवचनं भवति गजेन इति। अतः तेषु गजेन इति अशुद्धं रूपम् अस्ति। ग भागे कानिचन रूपाणि दत्तानि सन्ति। एतानि तृतीया विभक्ति रूपाणि सन्ति। तेषु अशुद्धं पदं किम् इति पश्यामः। लतया, सुप्रिया, रमया, निशया। लतया इति पदं लता शब्दस्य तृतीया विभक्तेः एकवचनरूपम् अस्ति, शुद्धम् अस्ति। सुप्रिया इति पदं शुद्धम् अस्ति वा? न, सुप्रिया इति पदं तृतीया विभक्तिरूपं नास्ति, अतः अशुद्धम् अस्ति। सुप्रिया इति पदस्य तृतीया विभक्तेः रूपम् अस्ति सुप्रियया इति। रमया इति रमाशब्दस्य तृतीया विभक्तेः एकवचनम् अस्ति, शुद्धम् अस्ति। निशया इति पदं निशा शब्दस्य तृतीया विभक्तेः एकवचनरूपम् अस्ति, शुद्धम् अस्ति। अतः अत्र सुप्रिया इति अशुद्धं पदम् अस्ति। घ भागे कानिचन पदानि दत्तानि सन्ति। एतानि स्त्रीलिङ्गशब्दानां सम्बोधनपदानि सन्ति। तानि पश्यामः। लते, रमे, माते, प्रिये। प्रथमं पदम् अस्ति लते। लते इति लता शब्दस्य सम्बोधनपदम् अस्ति, शुद्धम् अस्ति। रमे इति रमा शब्दस्य सम्बोधनपदम् अस्ति, शुद्धम् अस्ति। माते इति पदं शुद्धम् अस्ति वा? न, माते इति पदं शुद्धं न अस्ति। तर्हि शुद्धं किम्? मातृपदस्य सम्बोधनपदम् अस्ति मातः इति। प्रिये इति पदं प्रिया शब्दस्य सम्बोधनपदम् अस्ति, शुद्धम् अस्ति। अतः अत्र माते इति अशुद्धं पदम् अस्ति। ङ भागे कानिचन क्रियापदानि दत्तानि सन्ति। एतानि लट् लकारस्य प्रथमपुरुषस्य एकवचनरूपाणि सन्ति। तेषु किम् अशुद्धम् इति पश्यामः। लिखति, गर्जति, फलति, सेवति। लिखति इति पदम् अस्ति, शुद्धम् अस्ति। गर्जति इति पदम् अस्ति, शुद्धम् अस्ति। फलति इति पदम् अस्ति, शुद्धम् अस्ति। सेवति इति पदम् अस्ति, शुद्धं किम्? न, सेवति इति पदं शुद्धं न अस्ति। शुद्धं पदं सेवते इति भवति। तर्हि अत्र सेवति इति अशुद्धं पदम् अस्ति। चतुर्थः अभ्यासः। मञ्जूषातः समानार्थकपदानि चित्वा लिखत। मञ्जूषायां कानिचन पदानि दत्तानि सन्ति। तानि पश्यामः। प्रसन्नतायाः चिकित्सकं लब्ध्वा शरीरस्य दक्षाः इति। प्रथमं पदम् अस्ति प्राप्य इति। प्राप्य इति शब्दस्य अर्थः भवति पाकर इति हिंदी भाषायां। किं प्रसन्नतायाः इति शब्दः प्राप्य इत्यस्य समानार्थकं वा? न। किं चिकित्सकम् इति पदं प्राप्य इत्यस्य समानार्थकं वा? न। किं लब्ध्वा इति पदं
प्राप्य इत्यस्य समानार्थकं वा? आम्, यतोहि लब्ध्वा इत्यस्य अपि अर्थः पाकर भवति। तर्हि लब्ध्वा एव प्राप्य इत्यस्य समानार्थकं पदम् अस्ति। अग्रिमं पदम् अस्ति कुशलाः इति। कुशलाः इत्यस्य अर्थः भवति निपुणाः। कुशलाः इति पुंलिङ्गस्य कुशलशब्दस्य प्रथमा विभक्तेः बहुवचनरूपम् अस्ति। इदानीं मञ्जूषायां पश्यामः कानि बहुवचनान्तपदानि सन्ति। तत्र दक्षाः इति एकः एव बहुवचनान्तपदम् अस्ति, यस्य अर्थः अपि समानः एव भवति, निपुणाः इति। अतः कुशलाः इत्यस्य समानार्थकं पदम् अस्ति दक्षाः इति। अग्रे पश्यामः किं पदम् अस्ति हर्षस्य इति। हर्ष इत्यस्य षष्ठी विभक्तेः एकवचनम् अस्ति हर्षस्य इति। हर्षस्य इत्युक्ते प्रसन्नता का, ऑफ हैप्पीनेस। मञ्जूषायां हर्षस्य समानार्थकं पदम् अस्ति प्रसन्नतायाः इति। अग्रिमं पदम् अस्ति देहस्य इति। देह शब्दस्य षष्ठी विभक्तेः एकवचनम् अस्ति देहस्य इति। देह शब्दस्य षष्ठी विभक्तेः एकवचनम् अस्ति देहस्य इति। देहः इत्युक्ते शरीरम्। तर्हि देहस्य समानार्थकं पदं किम्? देहस्य समानार्थकं पदम् अस्ति शरीरस्य इति। अग्रे किं पदम् अस्ति पश्यामः वैद्यम् इति। वैद्यशब्दस्य द्वितीया विभक्तेः एकवचनम् अस्ति वैद्यम् इति। वैद्य इत्युक्ते डॉक्टर। इदानीं मञ्जूषायां पश्यन्तु वैद्यम् इति पदस्य एकमेव समानार्थकं पदम् अस्ति चिकित्सकम् इति। पञ्चमः अभ्यासः अधोलिखितानां प्रश्नानाम् उत्तराणि एकपदेन लिखत। क भागस्य प्रश्नः अस्ति मञ्चे कति बालकवयः उपविष्टाः सन्ति? पाठस्थं वाक्यं पश्यन्तु। पाठस्थवाक्ये किम् अस्ति? चत्वारः बालकवयः मञ्चस्य उपरि उपविष्टाः सन्ति। तर्हि मञ्चे कति बालकवयः उपविष्टाः सन्ति? उत्तरम् अस्ति मञ्चे चत्वारः बालकवयः उपविष्टाः सन्ति। अग्रिमः ख प्रश्नः अस्ति के कोलाहलं कुर्वन्ति? पाठं पश्यन्तु। पाठे एषः अंशः अस्ति अधः श्रोतारः हास्यकविताश्रवणाय उत्सुकाः सन्ति, कोलाहलं च कुर्वन्ति। अतः उत्तरम् अस्ति श्रोतारः कोलाहलं कुर्वन्ति इति। ग भागे प्रश्नः अस्ति गजाधरः कम् उद्दिश्य काव्यं प्रस्तौति? पाठं पश्यन्तु। पाठस्य प्रथमभागे एषः अंशः अस्ति प्रथमं तावत् अहम् आधुनिकं वैद्यम् उद्दिश्य स्वकीयं काव्यं श्रावयामि। अतः उत्तरम् अस्ति गजाधरः वैद्यम् उद्दिश्य काव्यं प्रस्तौति। घ भागे प्रश्नः अस्ति तुन्दिलः कस्य उपरि हस्तम् आवर्तयति? पाठं पश्यन्तु। पाठस्य मध्यभागे एषः अंशः अस्ति तुन्दस्य उपरि हस्तम् आवर्तयन्। अतः उत्तरम् अस्ति तुन्दिलः तुन्दस्य उपरि हस्तम् आवर्तयति। ङ भागे प्रश्नः अस्ति लोके पुनः पुनः कानि भवन्ति? पाठं पश्यन्तु। पाठस्य मध्यभागे एषः अंशः अस्ति परान्नं दुर्लभं लोके शरीराणि पुनः पुनः। तर्हि लोके पुनः पुनः कानि भवन्ति? उत्तरम् अस्ति लोके पुनः पुनः शरीराणि भवन्ति। च भागे प्रश्नः अस्ति किं कृत्वा घृतं पिबेत्? पाठं पश्यन्तु। पाठे एषः अंशः अस्ति यावत् जीवेत् सुखं जीवेत्, ऋणं कृत्वा घृतं पिबेत्। अतः उत्तरम् अस्ति ऋणं कृत्वा घृतं पिबेत्। षष्ठः अभ्यासः
मंजूषातः पदानि चित्वा कथायाः पूर्तिं कुरुता। अत्र एका कथा दत्ता अस्ति। मंजूषातः पदानि स्वीकृत्य कथा पूरणीया। मंजूषायां पदानि सन्ति, तानि पश्यामः। नासिकायामेव वारं वारं खड्गेन दूरं मित्रता मक्षिका व्यजनेन उपाविशत् छिन्ना सुप्तः प्रियः इति। इदानीं कथां पठामः। पुरा एकस्य नृपस्य एकः वानरः आसीत्। कीदृशः वानरः? मंजूषायां वानरः इति शब्दस्य विशेषणपदं किम् इति पश्यामः। आम्, तत्र प्रियः इति वानरः इत्यस्य विशेषणपदम् अस्ति। अतः रिक्तस्थाने प्रियः इति पदं योजनीयम्। पुरा एकस्य नृपस्य एकः प्रियः वानरः आसीत्। अग्रिमं वाक्यं पठामः। एकदा नृपः आसीत्। अधुना चित्रं पश्यन्तु। नृपः किं कुर्वन् आसीत्? नृपः शयनं कुर्वन् आसीत्। इदानीं मंजूषायां पश्यन्तु। सदृशं शब्दम् अन्विषन्तु। सदृशः शब्दः अस्ति सुप्तः इति। तर्हि एकदा नृपः सुप्तः आसीत्। अग्रिमं वाक्यं पठामः। वानरः तम् अविजयत्। अविजयत् इत्युक्ते पंखा किया। इदानीं चित्रं पश्यन्तु। वानरस्य हस्ते किम् अस्ति? वानरस्य हस्ते व्यजनम् अस्ति। तर्हि वानरः केन अविजयत्? मंजूषायां पश्यन्तु। व्यजनेन इति तृतीयान्तपदम् अस्ति। अतः पूर्णं वाक्यं भवति वानरः व्यजनेन तम् अविजयत् इति। अग्रिमं वाक्यं पठामः। तदैव एका नृपस्य नासिकायाम्। अस्मिन् वाक्ये एका इति स्त्रीलिङ्गपदम् अस्ति। इदानीं मंजूषायां पश्यन्तु। स्त्रीलिङ्गपदं किम् अस्ति? मंजूषायां त्रीणि स्त्रीलिङ्गपदानि सन्ति। मित्रता, मक्षिका, छिन्ना च। अत्र मक्षिका इति योग्यं पदम् अस्ति। तर्हि वाक्यं भवति तदैव एका मक्षिका नृपस्य नासिकायां। मक्षिका नृपस्य नासिकायां किम् अकरोत्? मंजूषायां लङ्लकारस्य एकं क्रियापदम् अस्ति। उपाविशत् इति। उपाविशत् इत्युक्ते बैठ गई इति। तर्हि सम्पूर्णं वाक्यं भवति तदैव एका मक्षिका नृपस्य नासिकायाम् उपाविशत्। अग्रिमं वाक्यं पठामः। यद्यपि वानरः व्यजनेन तां निवारयति स्म। मंजूषायाम् एकं शब्दम् अस्ति वारं वारम् इति। अतः अत्र वारं वारम् इति पदं योजनीयम्। यद्यपि वानरः वारं वारं व्यजनेन तां निवारयति स्म, तथापि सा पुनः पुनः नृपस्य उपविशति स्म। तथापि सा पुनः पुनः नृपस्य कुत्र उपविशति स्म? मंजूषायाम् एकः शब्दः अस्ति नासिकायामेव। अतः पूर्णं वाक्यं भवति तथापि सा पुनः पुनः नृपस्य नासिकायामेव उपविशति स्म। तदा वानरः किम् अकरोत्? अन्ते सः मक्षिकां हन्तुं प्रहारम् अकरोत्। चित्रं पश्यन्तु। अन्ते सः मक्षिकां हन्तुं केन प्रहारम् अकरोत्? मंजूषायाम् एकं तृतीयान्तपदम् अस्ति खड्गेन इति।
अतः पूर्णं वाक्यं भवति अन्ते सः मक्षिकां हन्तुं खड्गेन प्रहारम् अकरोत्। तदा किम् अभवत् इति पश्यामः। मक्षिका तु उड्डीय गता। मक्षिका तु उड्डीय कुत्र गता? मञ्जूषायाम् एकं पदम् अस्ति, दूरम् इति। अतः वाक्यं भवति मक्षिका तु उड्डीय दूरं गता इति। अग्रे अस्ति किन्तु खड्गप्रहारेण नृपस्य नासिका अभवत्। खड्गप्रहारेण नृपस्य नासिका किम् अभवत्? मञ्जूषायां पश्यन्तु, एकं पदम् अस्ति छिन्ना इति। छिन्ना इत्युक्ते टूटना इति हिंदी भाषायाम्। अतः सम्पूर्णवाक्यं भवति किन्तु खड्गप्रहारेण नृपस्य नासिका छिन्ना अभवत्। अन्तिमं वाक्यं पठामः। अत एवोच्यते मूर्खजनैः सह नोचिता इति। मञ्जूषायाम् एकम् एव पदम् अवशिष्टम् अस्ति, मित्रता। अधुना पूर्णं वाक्यं भवति अत एवोच्यते मूर्खजनैः सह मित्रता नोचिता इति। अधुना सप्तमम् अभ्यासं पठामः। विलोमपदानि योजयत। प्रथमस्तम्भे कानिचन पदानि दत्तानि सन्ति, द्वितीयस्तम्भे विरुद्धार्थकानि पदानि दत्तानि सन्ति, तानि यथायोग्यं योजयामः। प्रथमं पदम् अस्ति अधः इति। अधः इत्यस्य विलोमपदं किम्? अधः इत्युक्ते नीचे, अंडर। अतः अधः इत्यस्य विलोमपदम् अस्ति उपरि, ऑन और अपॉन इति आंग्लभाषायाम्। अग्रे पश्यामः। अन्तः इत्यस्य विलोमपदं किम्? अन्तः इत्युक्ते अंदर, इनसाइड। अतः अन्तः इत्यस्य विलोमपदम् अस्ति बहिः इति। बहिः इत्युक्ते बाहर, आउटसाइड। अग्रे किं पदम् अस्ति इति पश्यामः। दुर्बुद्धे इत्यस्य विलोमपदं किम्? दुर्बुद्धे इत्यस्य विलोमपदम् अस्ति सुबुद्धे इति। अग्रे उच्चैः इति पदम् अस्ति। उच्चैः इत्यस्य विलोमपदं किम् अस्ति? उच्चैः इत्यस्य विलोमपदं नीचैः इति अस्ति। अग्रे पश्यामः। दुर्लभम् इत्यस्य विलोमपदं किम् अस्ति? दुर्लभम् इत्युक्ते डिफिकल्ट टू अटेन। तर्हि दुर्लभम् इत्यस्य विलोमपदम् अस्ति सुलभम् इति। सुलभम् इत्युक्ते इजिली अटेनेबल। एतावता चतुर्थपाठस्य अभ्यासभागः समाप्तः। अग्रिमपाठे पुनर्मिलामः। धन्यवादः।